शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। अनुमितिकरणमनुमानं परामर्शजन्यं ज्ञानमनुमितिः। अनुमानं लक्षयति अनुमितिकरणमिति। अनुमितेः लक्षणमाह परामर्शयति तथा च परामर्शजन्यत्वे सति ज्ञानत्वम् इति अनुमितेः लक्षणम् इति जातम्। इदानीम् अत्र आशङ्का ननु संशयोत्तरप्रत्यक्षे अतिव्याप्तिः इति। संशयोत्तरप्रत्यक्षे अतिव्याप्तिः इति मतविशेषे नाम इदानीं संशयः भवति आदौ किम् अयं स्थाणुर्वा न वा इति संशयः भवति। तदुत्तरं प्रत्यक्षं नाम अयं पुरुषो न अयं पुरुषो न इति विपरीतदर्शनानन्तरम् अयं स्थाणुरेव अथवा अयं स्थाणुर्न इति विपरीतविरोधिनिश्चयानन्तरं पुरुषः एव इति निश्चयः जायते। तत्र केषाञ्चिन् मते किं भवति इत्युक्तौ विशेषदर्शनं नाम विपरीतदर्शनोत्तर निश्चयं प्रति विशेषदर्शनं कारणम् इति केषाञ्चिन् मतं। विशेषदर्शनं नाम किम्? इदानीं स्थाणुर्वा पुरुषो वा, स्थाणुः नाम किं? यत् न चलति, नाम स्टाट्यू इति स्वीकरोतु स्थाणुः इति। दूरात् पश्यामश्चेत् तत् पुरुषः वा भवति वा स्थाणुर्वा भवति वा इति न ज्ञायते, किन्तु तदुत्तरं नास्ति अयं स्थाणुर्न पुरुषः एव इति। अयं पुरुषः एव इति कथं निश्चयः जायते इति चेत् तत्र किमपि पुरुषत्वस्य निश्चायकं किम्? अयं पुरुषः इति अभिप्रायः कः इत्युक्तौ पुरुषत्वविशिष्टः अयम् इति। तर्हि पुरुषत्वं तत्र कथं निश्चीयते इति चेत् तत्र किमपि करादिमत्वम् अस्ति, करादिमत्वम् अस्ति इति किञ्चित् तत्र हेतुः अपेक्षते, लिङ्गम् अपेक्षते। यथा इदानीं साधारणतया इदं सामान्य रीत्या पश्यामश्चेत् इदानीं स्त्रीणां विवाहो जातः इति कथं ज्ञायते अस्माकं संस्कृतौ? मंगलसूत्रं दृष्ट्वा ज्ञायते महोदय। तद् अन्यत् पुनः इतर किम् उत्तरदेशे चेत् अत्र सिन्दूर् भवति। अस्माकं प्रदेशे अत्र सिन्दूर् नियमेन ध्रियते इति नास्ति। तर्हि तत्र पादयोः पश्यन्ति, पादयोः अङ्गुलीषु किमपि तत्र अङ्गुलीकं तत्र ध्रियते। तर्हि इदं भवतु आदौ संशयः भवति अस्याः विवाहो जातो वा न वा, अस्याः विवाहः जातः इति। तर्हि तत्र किं लिङ्गं? लिङ्गं नाम स हेतुः कः? इदं किमपि दृष्टं, मङ्गलसूत्रं दृष्टं, सिन्दूर् दृष्टं तत्र इत्येवं रूपेण भवति। तद्वत् अयं तत् विशेषदर्शनं किं किं विवाहसंस्कारस्य व्याप्यं किमपि दृष्टं तत्र चिह्नं। तद्वत् अयं पुरुषः इति वक्तव्ये तत्र निश्चायकं किम् इति चेत् करादिमत्वं, करादिकमस्ति, अतः अयं पुरुषः एव इति। तर्हि तदेव उच्यते स्थाणुपुरुषसंशयानन्तरम् अयं स्थाणुर्वा पुरुषो वा इति संशयानन्तरं पुरुषत्वव्याप्यकरादिमानयम् इति परामर्शे सति अस्यैव परामर्शस्य विशेषदर्शनम् इत्यपि संज्ञा भवति। परामर्शे इदं तु पुरुषत्वव्याप्यकरादिमानयम् इति तु परामर्शः एव, वह्निव्याप्यधूमवानयम् इतिवत् अयमपि परामर्शः एव। तदुत्तरं किं भवति? पुरुषः एव इति प्रत्यक्षं जायते। तर्हि इदानीं किं जातं? पुरुषः एवेति इदं यत् प्रत्यक्षं संशयोत्तरं यत् प्रत्यक्षं यत् विशेषदर्शनेन जातं तत्र विशेषदर्शनरूपपरामर्शजन्यत्वं ज्ञानत्वं चास्ति इति कृत्वा परामर्शजन्यत्वे सति ज्ञानत्वम् इत्यनुमितेर्लक्षणं तत्र अस्ति इति अतिव्याप्तिः।
इत्याशङ्का। तर्हि तत्र एकदेशनां पुनश्शङ्का किमित्युक्तौ तत् प्रत्यक्षमिति किमर्थं स्वीकर्तव्यम्? अनुमितिरेव भवतु पुरुषः एव इत्यनुमितिरेव भवतु, किमर्थं तत् प्रत्यक्षमिति स्वीकर्तव्यम् इति आशङ्का। न च तत्र अनुमितिरेवेति वाच्यम् इति चेत् तथा उच्यते, तथा न पुरुषं साक्षात् करोमि इत्यनुव्यवसाय विरोधात्। अनुभवे कथमस्ति इत्युक्तौ यत्र विशेषदर्शनं जातं तदुत्तरं पुरुषः एवेति ज्ञानं जातं, तदुत्तरं यः अनुव्यवसायः भवति तत् कथमस्ति? पुरुषम् अनुमिनोमि इति नास्ति, पुरुषं साक्षात् करोमि इत्यस्ति। यदि पुरुषम् अनुमिनोमि इति अनुभवः स्यात्, सपरानुव्यवसायः स्यात्, तर्हि तत्र अनुमितिर्जायते इति वक्तुं शक्येत। किन्तु तत्र साक्षात् करोमि इत्यस्ति, साक्षात् करोमि इत्यनुव्यवसाये विषयः कः भवति? प्रत्यक्षं भवति, अनुमितिर्न। अनुमिनोमि इत्यनुव्यवसाये अनुमितिर्भवति। तर्हि अनुव्यवसायस्तु एवमस्ति इत्यतः तत्र अनुमितिः इति वक्तुं न शक्यते। तथा च संशयोत्तरप्रत्यक्षे परामर्शजन्यं ज्ञानम् अथवा परामर्शजन्यत्वेषज्ञानत्वम् इत्यनुमितिलक्षणस्य अतिव्याप्तिरस्ति इति चेत् न पक्षता सहकृतपरामर्शजन्यत्वस्य विवक्षितत्वात्। तर्हि तत्र सहकारिकारणं पुनः यथा अभावप्रत्यक्षे अनुपलब्धिः सहकारिकारणमित्युक्तम्, अनुपलब्धि सहकृत इंद्रिय सन्निकर्षः तत्र कारणम् इति यथा वा उक्तं, तद्वत् प्रकृते न केवलं परामर्शः अनुमितिं प्रति कारणम् अपि तु पक्षता सहकृत परामर्शः अनुमितिं प्रति कारणं भवति इति उच्यते। तर्हि संशयोत्तर प्रत्यक्षस्थले तत्र तु पक्षता नास्ति, पक्षतायाः तत्र सत्त्वं नास्ति। तर्हि पक्षता नाम का इति चेत् सिषाधैषा विरह सहकृत सिद्ध्यभावः पक्षता। सिषाधैषा विरह सहकृत नाम सिषाधैषा विरह विशिष्ट सिद्ध्यभावः पक्षता इति। तर्हि इदं पूर्वम् आगतं वा? सिषाधैषा विरह विशिष्ट सिद्ध्यभावः इति पूर्वम् आगतं वा? नागतं महोदय। तर्हि अत्र इदं प्रायः तत्र आगतं खलु, साध्यसन्देहः पक्षता। न्यायबोधिन्यां नागतं वा? सन्देहविरवेऽपि घनगर्जनेन मेघानुमानात् साध्यसन्देहः न पक्षता, शिशैधैषा विरहविशिष्टसिद्ध्यभावः पक्षता। नागतं वा? नागतं वा? तर्हि अनुमितिः कदा भवति इत्युक्तौ यदा आदौ तावत् अनुमितिः कदा भवति इत्युक्तौ यदा पक्षे साध्यस्य सन्देहः अस्ति। पर्वते वह्निर् अस्ति न वा इति न ज्ञायते चेदेव अनुमितिर्भवति। यदि पर्वते वह्निरस्ति इति ज्ञायते तर्हि पुनः अनुमितेरपेक्षा अस्ति वा? अनुमितेः अपेक्षा नास्ति। तर्हि यदा पक्षे साध्यस्य निश्चयः भवति तदा अनुमितिर्न जायते। पक्षे साध्यस्य निश्चयः, तर्हि पक्षे साध्य निश्चयस्यैव सिद्धिः इति संज्ञा। किं सिद्धिः इति उच्यते। तर्हि सिद्धिः अनुमितिं प्रति प्रतिबन्धिका। सिद्धिः अनुमितिं प्रति प्रतिबन्धिका। सिद्धिर्नाम का? पक्षे साध्य निश्चयः। यदि पर्वते वह्निरस्ति इति निश्चयः अस्ति तर्हि पुनः पर्वते वह्निः वह्निविषयक अनुमितेः नैव जायते। कुतः? सिद्धिरूप प्रतिबन्धकस्य सत्त्वात्। अत्र शक्तिस्थले यत् उच्यते तत् किञ्चित् स्मर्तव्यं। तत्र किमुच्यते? दाहः कार्यं, वह्निः कारणं, चन्द्रकान्तमणिः प्रतिबन्धकं, सूर्यकान्तमणिः उत्तेजकम् इति उच्यते खलु। तर्हि तद्वत् चन्द्रकान्तमणिः यथा अस्ति तत् स्थाने इदानीं सिद्धिरस्ति। पुनः किमस्ति इत्युक्तौ नैयायिकानां मते यद्यपि सिद्धिः यदि भवति चेदपि कदाचित् सिषाधैषा अस्ति चेत्, सिषाधैषा नाम किं? साधयितुम् इच्छा सिषाधैषा नाम तस्य इच्छा अस्ति। अहं वह्नि धूमेन वह्निम् अनुमिनोमि इति तस्य इच्छा अस्ति। यदि इच्छा अस्ति चेत् इच्छा प्रबला, इच्छा उत्तेजिका भवति। तर्हि सिद्धिसत्त्वेपि सिषाधैषायाः सत्त्वे अनुमितिर्भवति इति उच्यते।
तर्हि सिषाधैषा किं भवति? उत्तेजिका भवति। उत्तेजकं नाम किं? वस्तुतः प्रतिबन्धकं नाम किम् इत्युक्तौ प्रतिबन्धकं कार्यस्य उत्पत्तौ निरोधकं यत् तत् प्रतिबन्धकम्। उत्तेजकं नाम किं? प्रतिबन्धकसत्त्वेपि यत्सत्त्वे कार्यम् उत्पद्यते तद् उत्तेजकं। यथा चन्द्रकान्तमणिसत्त्वेपि सूर्यकान्तमणिसत्त्वे दाहः जायते, तर्हि तद्वदेव सिद्धिरूपप्रतिबन्धकसत्त्वेपि सिषाधैषायाः सत्त्वे अनुमितिर्भवति इत्यतः सिषाधैषा उत्तेजिका। तर्हि कदा सिद्धिः प्रतिबन्धिका? यदा सिषाधैषा नास्ति सिद्धिरस्ति तदा एव प्रतिबन्धिका। यदा सिषाधैषा नास्ति सिद्धिरस्ति तदा एव प्रतिबन्धिका। तर्हि यथा वा दाहस्थले सूर्यकान्त मणि अभाव विशिष्ट चन्द्रकान्तमणिः प्रतिबन्धकम् इति उच्यते, तद्वत् प्रकृते अपि सिषाधैषा विरह विशिष्ट सिद्धिरेव अनुमितिं प्रति प्रतिबन्धिका। तर्हि तदभावः कारणम्। तर्हि सिषाधैषा विरह सहकृत इति अत्र उक्तम्। सिषाधैषा विरह सहकृतत्वं नाम सहकृतत्वं नाम किं? समानाधिकरण्यं। सिषाधैषा विरह समानाधिकरणा या सिद्धिः तादृशसिद्धेरभावः अपि अपेक्षते अनुमितौ। तर्हि अत्र सिषाधैषा विरहः सिद्धिः। सिद्धिः नाम किं? पक्षे साध्यनिश्चयः इत्युक्तं। पक्षे साध्यनिश्चयः कुत्र भवति? पक्षे साध्यनिश्चयः किं? कीदृशगुणः? महोदय प्रश्नः नावगतः। सिद्धिः इत्युक्तं खलु, सप्तपदार्थेषु सिद्धिः कुत्र अन्तर्भवति? सिद्धिर्नाम का? पक्षे साध्य सिद्धिः। साध्य निश्चयः। निश्चयः। निश्चयः नाम किम्? कः सः? गुणो वा द्रव्यं वा किमस्ति? सप्तपदार्थेषु सः कः? इदानीं सर्वम् इदानीं यद् निरूपणं तत् कस्य निरूपणमस्ति? प्रत्यक्षम्, अनुमानम्, उपमानम् अथवा प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दबोधः, इदं सर्वं किं? कस्य विभागाः? पदार्थानां। पदार्थानां वा? पदार्थेषु कस्य? कस्य निरूपणम् आरभ्य आगतम्? ज्ञानस्य नाम प्रत्यक्षं नाम ज्ञानस्य। तर्हि सिद्धिर्नाम किं? सिद्धिः नाम ज्ञानं। निश्चयः ज्ञानं वा न वा? एवं ज्ञानं भवति। तर्हि गुणे अन्तर्भवति। तर्हि तत् कुत्र भवति? गुणे अन्तर्भवति। भवतु गुणः कुत्रचित् भवेत्, तत् कुत्र भवति? ज्ञानाधिकरणम् आत्मा आत्मनि। आत्मनि भवति। तर्हि शिषाधैषा विरहः कुत्र भवति? सहकृतत्वम् उक्तं। सहकृतत्वं नाम किं? सामानाधिकरण्यम् इत्युक्तं। तर्हि इदानीं ज्ञानस्य केन सह सामानाधिकरण्यं वक्तव्यं? सिषाधैषा विरहस्य सामानाधिकरण्यं वक्तव्यं। सिषाधैषा विरहः नाम किं? सिषाधैषा नाम का पुनः? कः गुणः? साधयितुम् इच्छा। इच्छा। इच्छा कुत्र भवति? गुणे। कुत्र भवति? आत्मनि। आत्मनि। इच्छा विरहः सिद्धिः च एकस्मिन्नेव आत्मनि स्यात्, तदा एव सिषाधैषा विरह विशिष्टा सिद्धिः इति भवति। तादृशसिद्धेः अभावः प्रकृते कारणम्। अवगतम्? तर्हि नाम उदाहरणं किमस्ति? नाम सिषाधैषा नाम सिद्धिः अस्ति, ज्ञानमस्ति, पुनः साधयितुं किमपि नास्ति। पर्वते वदामि। इदानीं पर्वतो वह्निमान् इत्यनुमितिः जाता।
पूर्वं धूमः दृष्टः तदुत्तरं व्याप्तिस्मरणं जातं परामर्शो जातः तदुत्तरम् अनुमतिश्च जाता। इदानीम् इतः परं पुनः अनुमतिर्भवति वा? एकदा न भवति महोदय। किमर्थम्? अनुमितिरेव इदानीं सिद्धिः। अनुमितिं प्रति इदानीम् अनुमितिरेव प्रतिबन्धिका। इदं पूर्वमपि कदाचित् उक्तं। कार्यं प्रति प्रतिबन्धकं किं? कार्यमेव। एवं खलु? एतत् घटः यदा उत्पन्नः तदुत्तरं पुनः एतद् घटः कुतो नोत्पद्यते? एतद् घटरूप प्रतिबन्धकस्य सत्त्वात्। अतः एतद् घटस्य उत्पत्तौ किम् अपेक्षते? एतद् घटस्य अभावोऽपि अपेक्षते। एवञ्च अनन्तरम् तत्तु कार्योत्पत्तिस्थले अत्र तु कथमस्ति इत्युक्तौ अनुमितिरेव अनुमितिं प्रति प्रतिबन्धिका। किमर्थम्? अनुमितिः निश्चयात्मिका भवति। तदुत्तरं पुनः यद् ज्ञातव्यं तद् ज्ञातं चेत् पुनः अनुमानस्य अपेक्षा नास्ति। तर्हि किं जातं? पर्वतो वह्निमान् इत्यनुमितिरुत्पन्ना। परं नैयायिकैः किमुच्यते? यद्यपि पर्वतो वह्निमान् इति अनुमितिरुत्पन्ना तथापि मम इच्छा अस्ति पर्वते धूमेन वह्निमनुमिना अनुमिनुयाम् इति मम इच्छा भवति चेत् अहं जानामि चेदपि अहं पुनः किम् अनुमिनोमि। दृष्टेऽपि करिणि चीत्कारेण अनुमिमते तर्करसिकाः इति उच्यते। तत्र अन्यत्र नव्यन्यायग्रन्थे तत्र तत्त्वचिन्तामणौ उच्यते। नाम करी नाम हस्ति यः अस्ति सः गजः अग्रे नाम पुरतः दृश्यते, तथापि न्यायरसिकः कथं भवति इत्युक्तौ न अहं तस्य चीत्कारेण सः अस्ति इति अहम् अनुमिनोमि इति वदति। गजः एव दृश्यते साक्षात्, तथापि तस्य अनुमित्सा। यतः किम्? अहं तर्करसिकः। तर्करसिकानां कथं भवति इत्युक्तौ सर्वदा अनुमानेन ज्ञातव्यम् इति उत्कटेच्छा। तर्हि इच्छा किं भवति? प्रबला भवति। अत एव दृश्यते किं कामिनी जिज्ञासावत् उत्तेजिका इति उच्यते। कामिनी जिज्ञासा नाम कस्याश्चित् स्त्रियः उपरि तथा इच्छा अस्ति, सा नास्ति चेदपि अस्ति इव भाति। किमर्थम्? इच्छा तथा तथा तत् इदं भवति इति। तद्वदेव यदि सिषाधीशा अस्ति तर्हि किमस्ति इदानीं? पर्वतो वह्निमान् इति मम अनुमितिरस्ति चेदपि सिद्धिरस्ति। पर्वतो वह्निमान् इत्यनुमितिरेव इदानीं सिद्धिर्जाता अस्ति चेदपि, अथवा अहं साक्षात् मम किं समीपे एव नाम तत्र मम पुरतः एव अग्निरस्ति, पर्वते वह्निरस्ति इत्यहं द्रष्टुं शक्नोमि। दृष्ट्वापि मम इदानीं पर्वते धूमेन वह्निमनुमिनुयाम् इति मम इच्छा जाता। तर्हि तत्र अनुमितिर्जायते। पर्वतो वह्निमान् इति पुनः अनुमितिर्जायते। इदं किमर्थमिति चेत् इच्छावशात् जायते तावदेव। एवं खलु? कदाचित् एवं भवति, बुभुक्षा न भवति, नाम तत्र भोक्तुमिच्छा भवति, वस्तुगत्या तत्र बुभुक्षा नास्ति। खाने की इच्छा है मगर भूख नहीं है। भूख के बिना भी खाने के लिए मन होता है कभी कभी। तर्हि इदं किं? वस्तुगत्या तत्र भोक्तव्यं नास्ति खलु, तथापि बुभुक्षावशात् किं भुज्यते वा न वा? भुज्यते। तर्हि इच्छा तथा उत्तेजिका भवति। तर्हि किं जातं? पर्वते धूमेन वह्निमनुमिनुयाम् इति इच्छावशात् पुनः अनुमितिर्जायते। तर्हि इदानीम् इयं सिद्धिः या अस्ति, पर्वतो वह्निमान् इति यः निश्चयः, सः कदा प्रतिबन्धको भवति? यदि धूमेन पर्वते वह्निमनुमिनुयाम् इति इच्छा नास्ति तदा एव इयम् अनुमितिः अयं निश्चयः अनुमितिं प्रति प्रतिबन्धकं भवति। तर्हि किं जातम्? इदानीं सिषाधीशा विरह विशिष्टा या सिद्धिः सा एव प्रतिबन्धिका, तदभावश्च कारणम् अनुमितिं प्रति। तर्हि तदेव उच्यते अत्र सिषाधीशा विरह सहकृतसिद्ध्यभावः। सहकृतत्वं नाम किं? सामानाधिकरण्यं। तथा च सिषाधीशायाः विरहः एवं सिद्धिः, अनयोः मध्ये तत्र सामानाधिकरण्यम् अपेक्षते। तादृश
सिद्धेश्च अभावः एव अनुमितौ कारणम् इति उच्यते। सुषाधैषा सिद्धि साध्यसिद्धिः अनुमितिप्रतिबन्धिका। साध्यसिद्धिः नाम किं? साध्यनिश्चयः, सा अनुमितिप्रतिबन्धिका। सिद्धिसत्त्वेपि नाम पर्वतो वह्निमान् इति निश्चयसत्त्वेपि अनुमिनुयाम् इति इच्छायां सत्यां, पर्वते धूमेन वह्निमनुमिनुयाम् इति इच्छायां सत्यां अनुमिति दर्शनात् सिषाधैषा उत्तेजिका। उत्तेजिका नाम का? या प्रतिबंधकस्य सत्त्वे यत्सत्त्वे कार्यमुत्पद्यते सा तदुत्तेजकम्। तर्हि सिद्धिसत्त्वेपि पर्वतो वह्निमान् इति निश्चयसत्त्वेपि यत्सत्त्वे पर्वते वह्निमनुमिनुयामिति इच्छायां सत्याम् अनुमितिर्भवति इत्यतः सा उत्तेजिका भवति। ततश्च उत्तेजकाभाव विशिष्टमण्यभावः दाहकारणत्ववत्। मन्यभावः इत्यस्य तत्र मण्यभावः। दाहस्थले यथा वा उत्तेजकाभावः, उत्तेजकं किं? सूर्यकान्तमणिः। सूर्यकान्तमण्यभाव विशिष्टचन्द्रकान्तमणेः अभावः यथा वा दाहं प्रति कारणं, तद्वत् सिषाधैषा विरह सहकृत सिद्ध्यभावस्यापि अनुमिति कारणत्वम्। अतः सिषाधैषा नाम पक्षता सहकृत परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। पूर्वोक्तस्थले एतादृश सिषाधैषा विरह विशिष्ट सिद्ध्यभावः नास्ति। तत्र किमर्थं? निश्चयः अस्ति तत्र इत्यतः। अत्र किञ्चित् चिन्तनम् अपेक्षते इति भाति। अयं विषयः नूतनः। कथम् उत्तेजकं नाम उत्तेजकं नाम किं, प्रतिबन्धकं नाम किम्, अनन्तरम् अनुमितिस्थले कुतः आदौ इदं द्रष्टव्यम्। अनुमानम् अस्माभिः कुत्र क्रियते, कुत्र अपेक्षते अनुमानं? यत्र इन्द्रियैः न ज्ञायते विषयः तत्र अनुमानस्य अपेक्षा अस्ति। तर्हि यत्र इन्द्रियेणैव ज्ञातुं शक्यते तर्हि पुनः तत्र अनुमानस्य अपेक्षा नास्ति इति वास्तविकी स्थितिः। यदि इन्द्रियेण ज्ञायते तर्हि निश्चयात्मकं ज्ञायते। निश्चयात्मकं ज्ञायते चेत् पुनः अनुमितिर्नैव उत्पद्यते। किमर्थं? प्रतिबन्धकस्य सत्त्वात्। किन्तु तथापि इदानीम् अत्र कश्चन विशेष पक्षः नैयायिकानां यत् अत्र इच्छासत्त्वे तु अवश्यं भवति इत्यतः पुनः तत्र एवं रीत्या। तर्हि तत्र सिषाधैषा विरह वैशिष्ट्यं सिद्धौ इति मया उक्तं। सिद्धौ नाम वैशिष्ट्यं नाम सामानाधिकरण्यम्। अयं पुनः सामानाधिकरण्यम् इदं पुनः केन सम्बन्धेन, काभ्यां सम्बन्धाभ्यां पुनः अयं सामानाधिकरण्यम् इत्यादिकं भवद्भिरेव चिन्तनीयम्, अहं न वदामि। सिषाधैषा विरहस्य सिद्ध्या सह सामानाधिकरण्यं किमन्तर्भावेण केन सम्बन्धेन सह तत्सामानाधिकरण्यं भवति इत्यादिकं भवद्भिः विचिन्त्य श्वः अग्रिमपाठे सूचयन्तु। महोदय एवम्।